नमस्ते वार्ता संस्कृतं प्रति स्वागतम्। इयमत्र अश्वती आदौ प्रमुखाः वार्ताः। सम्पूर्णं श्रद्धापि अयोध्यां प्रति भवति। अयोध्यायां राममन्दिरे धर्मध्वजस्य परिलसनं। श्रीरामजन्मभूमौ रामसेवकौ भूत्वा सरसङ्घचालकः प्रधानमन्त्री च। रामतत्त्वम् उपासनां कृत्वा भावुकः भूत्वा प्रधानमन्त्री। शताब्देः पश्चात् यावत् विश्वासिनः वृणां स्वस्थो प्राप्तकालः भवति इति प्रधानमन्त्री। दासत्व मनोभावस्य उन्मूलनं वास्तविकम् अभवत् इति प्रधानमन्त्री नरेन्द्रमोदी अवदत्। हैन्दव समाजाय शतपञ्चकस्य प्रतीक्षायै सफलताम् अवाप्तदिनम्। अयोध्यायां परिलसितं भगवध्वजं निश्चयेन शान्तिं प्रसारयिष्यति इति सरसङ्घचालक अवोचत्। अभिनेत्री आक्रमण प्रकरणे डिसेम्बर् मासस्य 8 दिनाङ्के भविष्यति विधिप्रस्तावः। अपराधकार्याय 8 वर्षकालान्तरम् अभवत्। 25,200 एप्रिल् मासस्य 11 दिनाङ्के वादविधिप्रस्तावस्य परिसमाप्तिः भविष्यति। न्यायविचारणासम्बन्धी पल्सर् सुनी प्रथम अपराधी भवति। अद्य आराधना स्वतन्त्रता दिनम्। 68-90 ऐतिहासिकरीत्या तळीमन्दिरे प्रचलित प्रतिषेधाचरणस्य स्मृतिदिनं भवति अद्य। बालरामपुरं महादेवमन्दिरस्य द्वारकीलनविषये महती प्रतिषेधः। उत्सवाघोषादयः कलुषितं कर्तुं गुप्ताभियोगः। त्रिपुणितुरा पूर्णत्रयीशा मन्दिरे भक्तजनानां नियन्त्रणं कर्तुं बौन्सर् जनान् नियुक्तवन्तः अधिकृताः इति वार्तांशः। आवश्यानुसारं रक्षिपुरुषाः न सन्ति इति देवस्वं समितिसदस्यानां प्रस्तावः। एथियोपिया देशे विशाल अग्निपर्वतस्फोटः। भस्मधूमस्य प्लवङ्गाः देहली राजस्थानदेशे च। आपत्ति पश्चात् व्योमयानानि रद्दीकृतानि। हेलिगुब्बी इत्यस्य विस्फोटः 10,000 वर्षस्य कालान्तरात् पश्चात्। वार्ताः विस्तरेण। अयोध्या श्रीराममन्दिरे राममन्दिरस्य ध्वजारोहणकर्म अनुष्ठीय प्रधानमन्त्री नरेन्द्रमोदी। राममन्दिरस्य 91,100 पादपरिधौ औन्नत्यवर्धित मुख्यकवाटस्य उपरि संस्थापित ध्वजस्तम्भे एव कर्म अकरोत् प्रधानमन्त्री। मन्दिरे आरतिम् अर्पितात् पश्चात् आसीत् ध्वजारोहणम्। कार्यक्रमे RSS सरसङ्घचालक डॉ मोहन भागवत, उत्तरप्रदेश मुख्यमन्त्री योगी आदित्यनाथ एवं वरिष्ठाः भागिनः आसन्। महती रक्षा प्रक्रमे आसीत् कार्यक्रमः। संक्षेपेण वदति चेत् सत्यमेवं भवति। अयोध्या भारतस्य हृदये गौरवं प्रदाति, शान्तिं प्रदाति एवं धर्मध्वजम् एकैक भारतीयेभ्यः च निहितं विहितं धर्मपरिलसनस्य प्रतीकं भवति। अतः कार्यक्रमस्य प्रत्येक मुहूर्तकालमपि अत्यधिकं धन्यनिमेषः एव। सर्वम् एकत्र ऐकतां दर्शितनगरी इव अयोध्या भासति। अत्युन्नतो विलसति धर्मध्वजः, न केवलं नगर्यम् आभारतं रामध्वजस्य परिलसनं सर्वेषां मनसि अपि सुखदायी शान्तिदायी इव तिष्ठन्ति इत्यत्र नास्ति सन्देहः। यावत् स्थास्यन्ति गिरयः सरितश्च महीतले तावत् रामायणकथा इव राममहिमायाः स्तुतिं करिष्यति ध्वजमित्यत्र सन्देहो नास्ति।
रामो विग्रहवान् कालात् पश्चादपि समीपे रामलल्ला इत्यस्य स्मृतिबोधः बालश्रीरामस्य वीथौ पुनः अपि बाल्यकालस्मृतौ पर्यटनं भवति। जाति राजनैतिकभेदं विना सर्वेषां सान्निध्ये धन्यो भवति मुहूर्तोऽयं सामाजिक सामञ्जस्य साक्षात्कारभूमिः। एवं भारतस्य हृदये परिलसति ध्वजोऽयं। वार्तादलं जनम्। हैन्दवसमाजाय शतपञ्चकस्य प्रतीक्षायै सफलताम् अवाप्तदिनं भवति अद्य। अयोध्यायां परिलसितं भगवद्ध्वजं निश्चयेन शान्तिं प्रसारयिष्यति इति सरसङ्घचालक अवोचत्। आराष्ट्रम् अयोध्यायाः ध्वजारोहणं प्रत्येकराज्याय अपि गौरवतां प्रदाति इतिहासस्य आत्मीयतायाः च प्रस्फुरणं तत्र प्रसरति, सरसङ्घचालक अवोचत्। अयोध्यायां ध्वजारोहणात् पश्चात् भाषमाणः आसीत् अयम्। जो कभी अयोध्या में फहराता था और संपूर्ण विश्व में अपने आलोक से सुख शांति प्रदान करता था, वो ध्वज आज फिर से नीचे से ऊपर चढ़ता हुआ और अपने शिखर पर विराजमान होता हुआ हमने अपनी आंखों से देखा है, इसी देह में देखा। ध्वज प्रतीक होता है। इतना ऊंचा ध्वज चढ़ाना कितना समय लगा आप जानते हैं? मंदिर बनने में भी समय लगा, 500 साल छोड़े तो भी 30 साल तो लगे ही। उस मंदिर के रूप में हमने कुछ तत्वों को ऊपर पहुंचाया है। वैयक्तिकरूपेण नैव राम इत्युक्ते प्रभावः अस्य नाम भवति रामशब्दः इति प्रधानमन्त्री नरेन्द्रमोदी अवदत्। 47-उत्तर-2000-तमवर्षकाले भारतम् एकैककणे अपि यदि विकासः भवेत् तर्हि प्रत्येकनागरिकस्यापि चित्ते रामभावस्य जागरणं प्राप्तव्यमस्ति। एवं सङ्कल्पाय दिनात् अन्यं शुभमुहूर्तं नास्ति इति च मोदी अवदत्। राम यानी आदर्श, राम यानी मर्यादा, राम यानी जीवन का सर्वोच्च चरित्र, राम यानी सत्य और पराक्रम का संगम। दिव्य गुणे शक्र समो रामः सत्य पराक्रमः। राम यानी धर्म पथ पर चलने वाला व्यक्तित्व। रामः सत्पुरुषो लोके सत्यः सत्यपरायणः। राम यानी जनता के सुख को सर्वोपरि रखना, प्रजा सुखत्वे चंद्रस्य। राम यानी धर्म और क्षमा का दरिया। वसुधाया क्षमा गुणे है। राम यानी ज्ञान और विवेक की पराकाष्ठा। धर्मस्य प्रभावं निष्प्रभं कर्तुं न शक्यते इत्यस्य प्रामाणिकता भवति राममन्दिरस्य धर्मध्वजमिति यूपी मुख्यमन्त्री योगी आदित्यनाथ अवदत्। राष्ट्राय नवयुगस्य आरम्भः। रामजन्मभूमिमन्दिराय सम्प्रवृत्तं प्रतिषेधाचरणं स्मृतिं कारयत योगी आदित्यनाथजी। राष्ट्रीय स्वयंसेवकसङ्घाय यदा सत्तां प्राप्तः तदा एव रामलल्ला भाविनीकालस्य शुभप्रतीक्षां प्रस्फुरितमिति च योगी आदित्यनाथ अवदत्। केरले कुम्भमेळा समानवद् माघमहोत्सवं समायोजयिष्यति इति सूचना। 26-उत्तर-2000-तमवर्षस्य जनवरी मासस्य 18 दिनाङ्कात् आरभ्य फेब्रुवरी मासस्य 3 दिनाङ्कपर्यन्तं भविष्यति उत्सवाचरणम्। तिरुनावाय नावामुकुन्दमन्दिरं भवति महोत्सवस्य वेदिका। महामण्डलेश्वर स्वामी आनन्दवनं भारती महाराज इत्यस्य नेतृत्वे सङ्घाटकसमिति मेलनं सम्प्रवृत्तमस्ति।
वार्ता संस्कृतम् अत्र सम्पद्यते। अग्रिमवार्ता संस्कृतं श्वः सायं पादोन 5:00 अधिकवार्तानां दृश्यानां कृते जनम् tv.com सन्दृश्यतां। शुभं भूयात्।